श्रीराम। द्युतिमाने तदाख्याय रामो वानरसंवृतः हृष्टापुष्टजनाकीर्णम् अयोध्यां प्रविवेशः द्युतिमाने तदाख्याय रामो वानरसंवृतः हृष्टापुष्टजनाकीर्णम् अयोध्यां प्रविवेशः द्युतिमाने तदाख्याय रामो वानरसंवृतः हृष्टापुष्टजनाकीर्णम् अयोध्यां प्रविवेशः ततो ह्यभ्युञ्चयन् पौराः पताकास्ते गृहे ततो ह्यभ्युञ्चयन् पौराः पताकास्ते गृहे ऐक्ष्वाकाध्युषितं रम्या माससादा पितृगृहम् ऐक्ष्वाकाध्युषितं रम्यमाससादा पितृगृहम् अथाब्रवीद्राजसुतो भरतं धर्मिणां वरम् अर्थोपाहितया वाचा मधुरं रघुनन्दनः अथाब्रवीद्राजसुतो भरतं धर्मिणां वरम् अर्थोपाहितया वाचा मधुरं रघुनन्दनः अथाब्रवीद्राजसुतो भरतं धर्मिणां वरम् अर्थोपाहितया वाचा मधुरं रघुनन्दनः पितुर्भवनमासाद्य प्रविश्य च महात्मनः कौसल्यां च सुमित्रां च कैकेयीमभिवाद्य च पितुर्भवनमासाद्य प्रविश्य च महात्मनः कौसल्यां च सुमित्रां च कैकेयीमभिवाद्य च पितुर्भवनमासाद्य प्रविश्य च महात्मनः कौसल्यां च सुमित्रां च कैकेयीमभिवाद्य च